Om Jai Sri Mahagam Ganapatiye Namaha. Om Namo Manjai Sri Rama. Today we will try to hear the slokas from Lord Sri Rama Pattabhishekam that are very effective to achieve a job or to solve any job or any other issues for that matter. This is like a Sanjeevani mantram. So let us try to hear the slokas from 31 till 35 from Lord Sri Rama Pattabhishekam and learn them. The text of these slokas are given in the description below. ततशत्रुञ्जयं नाम कुञ्जरं पर्वतोपमम् आरुरोह महातेजा सुग्रीवः प्लवगर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनां च निस्नैः प्रययौ पुरुषव्याघ्रस्त्वां पुरीं हर्म्यमालिनीं ददृशुस्ते समायान्तं राघवं सपुरःसरं विराजमानं वपुषा रथे नातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम् ॐ नमो जय श्रीराम।